सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। दशकं 58 त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे धेनवस्वैरसाराः तृणकुतुकनविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषी काक्यमीशां बभूवुः अनधिगतनिदाग क्रौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसरविसरदम्बस् याकुलास्तम्भमापुः तदनु सहसहायैर्दूरमन्विष्य सौरे गलितसरणिमुञ्जारण्यसञ्जातकेदं पशुकुलमभिवीक्ष्य क्षिप्रमान् नेतुमारात् त्वयि कदवदिः निर्जृम्भे सकलहरितिदीप्ते घोरपाङ्गारभीमे शिखिनिविगतमार्गा अर्धदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमधिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलताक्षेषु तेषु क्वनु तव दहनोऽसौ कुत्र मुञ्चाटवीसा सपदि ववृधिरेते हन्दपाण्डीरदेशे जय जय तव माया केयमीशेदि तेषां नुतिपिरुतितहासो पद्मनानाविलासः पुनरपि विपिनान्ते प्राचरक्पाटलादि प्रसवनिगरमात्र ग्राह्यघर्मानुभावे त्वयि विमुखमिवोच्चैस्तापभारं वहन्तं तव भजन वदन्तः पङ्गमुच्छोषयन्तं तव भुजवदुतञ्च भूरितेजप्रवाहं तपसमयमनैषीर्यामुनेषु स्थलेषु तदनु जलतजालैस्त्वत्वभुस्तुल्यभावेर्विकसदमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षतां वर्षवेलां क्षितिधरगुहरेषु स्वैरवासिव्यनैक्षिः कुहरतलनिविष्टं त्वां गिरिष्टं चिकिकुलगिरीन्द्रः नवकेका कागुभिस्तोत्रकारी स्फुटकुटलज्जकदम्बस्तोमपुष्पाञ्जलिञ्च प्रविदधनुपेजेत् देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन्काः भवनपुरपते त्वं देहि मे देहसौख्यं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।